प्रह्लादकृतनृसिंहस्तोत्रम्। प्रह्लाद उवाच। ब्रह्मादयः सुरगणा मुनयोऽथ सिद्धाः सत्त्वैकतानमतयो वचसां प्रवाहैः नाराधितुं पुरुगुणैरधुनापि पिप्रुः किं तोष्टुमर्हति समे हरिरुग्रजातेः मन्ये धनाभिजनरूपतपः श्रुतौजस्तेजः प्रभाव बलपौरुषबुद्धियोगाः नाराधनाय हि भवन्ति परस्य पुंसो भक्त्या तुतोऽस भगवान् गजयूथपाय विप्राद्विषड्गुणयुतादरविन्दनाभो पादारविन्दविमुखाच्छपचं वरिष्ठम् मन्ये तदर्पितमनोवचने हितार्थ प्राणं पुनाति सकुलं न तु भूरिमानः नैवात्मनः प्रभुरयं निजलाभपूर्णो मानं जनाद् विदुषः करुणो वृणीते यद्यज्जनो भगवते विदधीतमानं तच्चात्मने प्रतिमुखस्य यथा मुखश्रीः तस्मादहं विगतविक्लवयेश्वरस्य सर्वात्मना महि गृह्णामि यथा मनीषम् नीचो जया गुणविसर्गमनुप्रविष्टः पूयेत येन हि पुमाननुवर्णितेन सर्वेऽहं विधिकरास्तव सत्त्वधाम्नो ब्रह्मादयो वयमिवेशनचोद्विजन्तः क्षेमाय भूतय उतात्मसुखाय चास्य विक्रीडितं भगवतो रुचिरावतारैः तद्यच्छमन्युमसुरश्च हतस्त्वयाद्य मोदेत साधुरपि वृश्चिकसर्पहत्या लोकाश्च निर्वृतिमिताः प्रतीयन्ति सर्वे रूपं नृसिंहविभयाय जनाः स्मरन्ति नाहं बिभेम्यजिततेति भयानकास्य जिह्वार्कनेत्रभ्रुकुटीरभसोऽग्रदंष्ट्रात् आन्त्रस्रजः क्षतजकेसरशङ्कुकर्णा निर्ह्रादभीतदिगिभादरिभिन्नखाग्रात् त्रस्तोऽस्म्यहं कृपणवत्सलदुःसहोग्र संसारचक्रकदनाद्ग्रसतां प्रणीतः बद्धः स्वकर्मभिरुसत्तमतेऽङ्घ्रिमूलं प्रीतोपवर्गशरणं ह्वयसे कदा नु
यस्मात् प्रिया प्रियवियोगसयोगजन्म शोकाग्निना सकलयोनिषु दह्यमानः दुःखौषधं तदपि दुःखमतधियाहं भूमन् भ्रमाहि वद मे तव दास्ययोगम् सोऽहं प्रियस्य सुहृदः परदेवताया लीलाकथास्तव नृसिंहविरिञ्च गीताः अञ्जस्थितर्म्यनुगृढन् गुणवे प्रमुक्तो दुर्गाडिते पदयुगालयहंससङ्गः बालस्य नेहशरणं पितरौ नृसिंह नारदस्य चागदमुदन्वतिमज्जतो नौः तप्तस्य तत्प्रतिविधेर्य इहाञ्जसेष्टस्तावद्विभो तनुभृतां त्वदुपेक्षितानां यस्मिन्यतो यर्हि येन च यस्य यस्मात् दशमै यथा यदुतयस्त्वपरः परो वा भावः करोति विकरोति पृथक् स्वभावः संचोदितस्तदखिलं भवतः स्वरूपं माया मनः सृजति कर्ममयं बलीयः कालेन चोदितगुणानुमतेन पुंसः छन्दोमयं यद्जयार्पितखोडसारं संसारचक्रमजकोऽतितरे त्वदन्यः सत्वं हि नित्यविजितात्मगुणः स्वधाम्ना कालो वशीकृतविसृज्य विसर्गशक्तिः चक्रे विसृष्टमजयेश्वरखोडसारे निष्पीड्यमानमुपकर्ष विभो प्रपन्नम् दृष्टा मयादिविभोऽखिलधिष्ण्यपाना मायुः श्रियो विभव इच्छति याञ्जनोऽयम् एस्मत्पितुः कुपितहासविजृम्भितभ्रू विस्फुजितेन लुलिताः सतुते निरस्ताः तस्मादमुस्तनुभृता महमाशिषोऽज्ञ आयुः श्रियं विभवमेन्द्रियमाविरिञ्चात् नेच्छामि ते विलुलितानुर्विक्रमेण कालात्मनोपनय मां निजभृत्य पार्श्वम् कुत्रासि सहस्रुतिमुखा मृगतृष्णिरूपाः क्वेदं कलेवरमसे सरुजां विरोहः निर्वेद्यते न तु जनो यद्पीति विद्वान् कामानलं मधुलवैः समयन्दुरापैः क्वाहं रजः प्रभव एष तमोऽधिकेऽस्मिन् जातः सुरेतरकुले क्व तवानुकम्पा न ब्रह्मणो न तु भवस्य न वैरमाया एन्मेऽर्पितः शिरसि पद्मकरः प्रसादः नैषा परावरमतिर्भवतो ननु स्याज्जन्तोर्यथात्मसुहृदो जगतस्तथापि
संसेवया सुरतरोरिव ते प्रसादः सेवानुरूपमुदयो न परावरत्वम् एवं जनं निपतितं प्रभवाहि कूपे कामाभिकाममनुयः प्रपतन् प्रसङ्गात् कृत्वात्मसात् सुरर्षिणा भगवन् गृहीतः सोऽहं कथं नु सृजे तव भृत्य सेवाम् मत्प्राणरक्षणमनन्तपितुर्वधश्च मन्ये सुभृत्यदिशिवाक्यमृतं विधातुम् खड्गं प्रगृह्य यदवोच दशद्विधित्सु स्वामीश्वरो मदपरोवतुकं हरामि एकस्त्वमेव जगदेतदमुष्ययत्वमाद्यन्तयोः पृथगवस्यसि मध्यतश्च सृष्ट्वा गुणव्यतिकरं निजमाययेदं नानेव तैरवसितस्तदनुप्रविष्टः त्वं वा इदं सदसदीशभवस्ततोऽन्यो माया यदात्मपरबोद्धिरियं ह्यपार्था यद्यस्य जन्मनिधनं स्थितिरीक्षणं च तदवै तदेव वसुकालवदष्टितर्वोः न्यस्येदमात्मनि जगद्विलयाम्बुमध्ये शेषेत्मना निजसुखानुभवो निरीहः योगेन मीलितदृगात्मनिपीतनिद्रा स्तुर्ये स्थितो न तु तमो न गुणाश्च युङ्क्षे तस्यैव ते वपुरिदं निजकालशक्त्या सञ्चोदितप्रकृतिधर्मणयात्मगूढम् अम्भस्यनन्तशयनाद्विरमत्समाधे नाभिर्भूस्वकणिकावटवन्महाब्जम् तत्सम्भवः कविरतोऽन्ययदपश्यमानस्त्वां बीजमात्मनि ततं स्वबहिर्विचिन्त्य नाविन्ददब्धशतमप्सु निमज्जमानो जातेऽङ्कुरे कथमुहोपलभेत स त्वात्मयो निरतिविस्मितया स्थितोऽब्जं कालेन तीव्रतपसा परिशुद्धभावः त्वामात्मनि स भुवि गन्धमिवातिसूक्ष्मं भूतेन्द्रियाशयमये विततं ददर्श एवं सहस्रवदनाङ्घ्रिशिरः करोरु नासास्य कर्णनयनाभरणायुधाढ्यम् मायामयं सदुपलक्षितसन्निवेशं दृष्ट्वा महापुरुषमापमुदं विरिञ्चः तस्मै भवान् हयशिरस्तनुवं च बिभ्रत् वेदद्रुहावति बलौ मधुकैटभाख्यौ हत्वा नयच्छ्रुतिगणास्तु रजस्तमश्च सत्वं तव प्रियतमां तनुमामनन्ति इत्थं नृतेर्यगृसिदेवझखावतारैर्लोकान् विभावयसि हंसि जगत्प्रतीपान्
धर्मं महापुरुषपाशियुगानुवृत्तं छन्नः कलौ यद्भवस्त्रियुगोऽथ सत्वं नैतन्मनस्तव कथासु विकुण्ठनाथ सम्प्रीयते दुरितदुष्टमसाधु तीव्रम् कामातुरं हर्षशोकभयैषणार्तं तस्मिन् कथं तव गतिं विमृशामि दीनः जिह्वैकतोच्युतविकर्षति मा वितृप्ता शेष्णोत्यतस्त्वगुदरं श्रवणं कुतश्चित् घ्राणोन्यतश्च फलदृक्वच कर्मशक्तिर्बहूयः सपत्न्यैव गेहपतिं लुनन्ति एवं स्वकर्मपतितं भव वैतरण्या मन्योन्यजन्ममरणासनभीतभीतम् पश्यञ्जनं स्वपरविग्रहवैरमैत्रं हन्तेति पारचरपि प्रियमूढमद्य कोऽन्वत्र तेऽखिलगुरो भगवन् प्रयास उत्तारणेस्य भवसम्भवलोपहेतोः मूढेषु वै महदनुग्रहयार्तबन्धो किं तेन ते प्रियतनाननुसेवतां नः नैवोद्विजे परदुरात्यजवैतरण्यास्त्वद्वीर्यगायनमहामृतमग्नचित्तः सुचेततो विमुखचेतस इन्द्रियार्थ मायासुखाय भरमुद्वहतो विमूढान् प्रायेण देवमुनयः स्वविमुक्तिकामा मौनं चरन्ति विजनेन परार्थनिष्ठाः नैतान् विहाय कृपणान् विमुमुक्षयेको नान्यं त्वदस्य शरणं भ्रमतोऽनुपश्ये यन्मैथुनादिगृहमेधिसुखं हितोच्छं कण्डूयनेन करयोरिव दुःखदुःखं तृप्यन्ति नेह कृपणा बहुदुःखभाजः कण्डूतिवन्मनसिजं विसहेतधीरः मौनव्रतश्रुततपोऽध्ययनस्वधर्म व्याख्यारहोजपसमाधय आपवर्ग्याः प्रायः परं पुरुषते त्वजितेन्द्रियाणां वार्ता भवन्त्युत नवात्र तु दाम्भिकानां रूपे इमे सदसति तव वेदसृष्टे बीजाङ्कुराविव न चान्यदरूपकस्य योक्ताः समक्षमुभयत्र विचिन्वते त्वां योगेन वह्निमिव दारुषु नान्यतः स्यात् त्वं वायुरग्निवनिर्वियदम्बुमात्राः प्राणेन्द्रियाणि हृदयं चिदनुग्रहश्च सर्वं त्वमेव सगुणो विगुणश्च भूमन् नान्यत्वदस्त्यपि मनोवचसां निरुक्तं नैते गुणा न गुणिनो महदादयो ये सर्वे मनः प्रभृतयः सह देवमर्त्याः आद्यन्तवन्त उरुगाय विदन्ति हित्वा मेवं विमृश्य सुधियो विरमन्ति शब्दात्
तत्तेर्हत्तमो नमः स्तुतिकर्मपूजा कर्मस्मृतिश्चरणयोः श्रवणं कथायां संसेवया त्वयि विनेति खडङ्गया किं भक्तिं जनः परमहंसगतौ लभेत। नारद उवाच एतावद्वर्णितगुणो भक्त्या भक्तेन निर्गुणः प्रह्लादं प्रणतं प्रीतो यतमन्युरभासत। श्रीभगवानुवाच प्रह्लाद भद्रभद्रं ते प्रीतोऽहं ते सुरोत्तम वरं वृणे स्वाभिमतं कामपूरोऽस्म्यहं नृणाम्। मां प्रीणत आयुष्मन् दर्शनं दुर्लभं हि मे दृष्ट्वा मां न पुनर्जन्तुरात्मानं तप्तुमर्हति। प्रीणन्ति हथ मां धीराः सर्वभावेन साधवः श्रेयसकामा महाभागाः सर्वासामासि साम्प्रतिम्। एवं प्रलोभ्यमानोऽपि वरैर्लोकप्रलोभनैः एकान्तित्वाद् भगवति नैच्छत्तानसुरोत्तमः। इति श्रीमद्भागवते महापुराणे सप्तमस्कन्धे नवमेऽध्याये प्रह्लादकृतनृसिंहस्तोत्रं सम्पूर्णम्।